श्रीऋषिस्तुतिः विश्वामित्रवसिष्ठवत्स भरत व्यासङ्गिरो गौतमाः माण्डव्यात्रिपुलस्त्यधौम्यपुलः अष्टावक्रगर्गादयः मार्कण्डेयविभाण्डको शुकशता नन्दाश्वलोद्यालका विश्वे वैदिकधर्मरक्षक ऋषि व्रातः सदा पान्तु नः। यास्को गालवयाज्ञवल्क्य जनको जाबाल्यगस्त्यादयो भारद्वाज उतथ्यलोमश कृपाः सूतादयः शौनकः दुर्वासा भृगुभार्गवौ च कुशिकः शाण्डिल्यगर्ग्यायणी विश्वे वैदिकधर्मरक्षक ऋषि व्रातः सदा पान्तु नः। नन्दी नारद तुम्बुरुश्च कपिलो सौबास्कलो देवलः सिद्धास्ते सनकादयोरः गणः कौडिन्यशीव्यादय शृङ्गी गौतम शुस्य शृङ्गमनवो मान्धातमेधा ध्रुवाः विश्वे वैदिकधर्मरक्षक ऋषि व्रातः सदा पान्तु नः। शाको दीर्घतमा दधीचिरुपमन्यः पिप्पलादादयो बार्हस्पत्यकणादपाणिनि बृहस्पत्यासुरोन्द्रादयः शङ्खः पञ्चशिखः पराशरवृषा मेधातिथिर्मुदगलो विश्वे वैदिकधर्मरक्षक ऋषि व्रातः सदा पान्तु नः। मौद्गल्योऽथ धनञ्जयोऽसितभर द्वाजानलो धर्मराड् माण्डव्यासाङ्गिरसौ ययाति भरताः कण्वोत्तहारीतकः शक्तिः कश्यप काश्यपोच्चवनको वात्सायनश्चक्रतु विश्वे वैदिक धर्मरक्षक ऋषि व्रातः सदा पान्तु नः। वैशम्पायन पिप्पलायन बुधास्तौ जहनुकात्यायनो गोरक्षो जमदग्निजैमिनिषुन शेपाश्च सामस्रवाः गार्यः शाकलशाकटायन शकाः शाकस्य कोत्सादयो विश्वे वैदिकधर्मरक्षक ऋषि व्रातः सदा पान्तु नः। भीष्मो भागुरिपिङ्गलौ च सगरो द्रोणः सहस्त्रार्जुनो बुद्धो वामनकासकृत्स्नशबराः पाण्डवम्बरीषादयः आपस्तम्बपतञ्जलिपुरुर्वाः पुष्यः पृथुः पाण्डवाः विश्वे वैदिकधर्मरक्षक ऋषि व्रातः सदा पान्तु नः। देवापीर्वदन्तु सन्ततु गदा दाल्भ्योऽभिमन्युर्वसु रेभ्यः सौभरिजय बलि बलिमिति बौद्धायनो नैमिषः अश्वत्थामविलेशयो द्रुपदको नेमिः मृकण्डुरयमो विश्वे वैदिकधर्मरक्षक ऋषि व्रातः सदा पान्तु नः। आत्रेयो जनमे जय श्रवणकः सश्वेतकेतुर्लवः काकुततश्च विकुक्षि सञ्जयमः वीरः सुधन्वोदयः श्वेताशो नचिकेतलक्ष्मणपुरो श्रीक्षेमधन्वादयो विश्वे वैदिकधर्मरक्षक ऋषि
व्रातः सदा पान्तु नः लोकाक्षी च वसन्तनोदयनको सव्याग्रपादो जयः शाल्वः शूरकुशध्वजाज विदुरास्ते वासुदेवादयः ऋक्षेनारितुपर्णकर्णकदिवो दासेकलव्यादयो विश्वे वैदिक धर्म रक्षक ऋषि व्रातः सदा पान्तु नः प्रह्लादो डहरः सुभिक्ष्यललितौ शूरः शिलादित्यको बप्यो विक्रमभोजभतहरय स्ते गोपीचन्द्रादयः मानांशोदयनागनीपमलयाः पृथिवी प्रतापौ शिवौ विश्वे वैदिक धर्म रक्षक ऋषि व्रातः सदा पान्तु नः पेङ्गी भृङ्गी मरीचिकर्दम मुखाः कलमाशपादो यदुर् दुष्यन्तः सुरथः समाधिनहुषौ हर्षः प्रियादिव्रतः अन्ये चापि तुलाधर प्रभृतयो लर्कश्च पारस्करो विश्वे वैदिक धर्म रक्षक ऋषि व्रातः सदा पान्तु नः अग्निद्रोहरिरग्निबाहु सवनौ नाभिर्वसुः केतुमान् ज्योतिष्मान् द्युतिमानिलावृतहिरण् मद्रम्यकाहव्यकः पत्रः किं पुरुषः कृशाश्च ऋषभौ भद्राश्वमोख्याखिला विश्वे वैदिक धर्म रक्षक ऋषि व्रातः सदा पान्तु नः पुण्यास्ते मनवश्चतुर्दश शुभास्ते वालखिल्यादय इक्ष्वाकुः कुरुरन्ति देव रघवो रामो दिलीपोऽंशुमान् पालापङ्किरथो भगीरथकुसौ नागाश्च सेनादयो विश्वे वैदिक धर्म रक्षक ऋषि व्रातः सदा पान्तु नः सिंहालिच्छविमल्लशाहसहिताश्च चन्द्राश्च चोलादयो गुप्तावरधनवर्मदेव सहजाः शाक्याशका विक्रमाः चाणक्यश्चरकश्च सश्रुतभटौ नागो नृगो माधवो विश्वे वैदिक धर्म रक्षक ऋषि व्रातः सदा पान्तु नः अन्ये स्वस्वकृति प्रसिद्ध यशसो ब्रह्मर्षिराजर्षयः शत्रुघ्नो भरतोऽथ लक्ष्मण बली कृष्णोद्भवो सात्यकी प्रद्युम्नोऽप्यसमञ्जसो वृषहरिश्चन्द्रौ नरेन्द्रादयो विश्वे वैदिक धर्म रक्षक ऋषि व्रातः सदा पान्तु नः विश्वामित्रवसिष्ठवत्स भरत व्यासङ्गिरो गौतमाः माण्डव्यात्रिपुलस्त्यधौम्यपुलः अष्टावक्रगर्गादयः मार्कण्डेयविभाण्डको शुकशता नन्दाश्वलोद्यालका विश्वे वैदिक धर्म रक्षक ऋषि व्रातः सदा पान्तु नः यास्को गालवयाज्ञवल्क्य जनको जाबाल्यगस्त्यादयो भारद्वाज उतथ्यलोमशकृपाः सूतादयः शौनकः दुर्वासा भृगुभार्गवौ च कुशिकः शाण्डिल्यगर्ग्यायणी विश्वे वैदिक धर्म रक्षक ऋषि व्रातः सदा पान्तु नः
नंदी नारद तुम्बुरुश्च कपिलो सौभास्कलो देवलः सिद्धास्ते सनकादयोरः गणः कौंडिन्यशीव्यादय श्रृंगी गौतम शुस्य शृंगमनवो मान्धातमेधा ध्रुवाः विश्वे वैदिक धर्म रक्षक ऋषि व्रातः सदा पान्तु नः शाको दीर्घतमा दधीचिरुपमन्यः पिप्पलादादयो बार्हस्पत्यकणाद पाणिनि बृहस्पत्यासुरोन्द्रादयः शङ्खः पञ्चशिखः पराशरवृषा मेधातिथिर्मुदगलो विश्वे वैदिक धर्म रक्षक ऋषि व्रातः सदा पान्तु नः मौद्गल्योऽथ धनञ्जयोऽसितभर द्वाजानलो धर्मराड् माण्डव्यासाङ्गिरसौ ययाति भरताः कण्वोत्तहारीतकः शक्तिः कश्यपकाश्यपोच्चवनको वात्सायनश्चक्रतु विश्वे वैदिक धर्म रक्षक ऋषि व्रातः सदा पान्तु नः वैशम्पायन पिप्पलायन बुधास्तौ जहनुकात्यायनो गोरक्षो जमदग्निजैमिनिषुन शेपाश्च सामस्रवाः गार्यः शाकलशाकटायन शकाः शाकस्य कौत्सादयो विश्वे वैदिक धर्म रक्षक ऋषि व्रातः सदा पान्तु नः भीष्मो भागुरिपिङ्गलौ च सगरो द्रोणः सहस्त्रार्जुनो बुद्धो वामनकासकृत्स्नशबराः पाण्डवम्बरीषादयः आपस्तम्ब पतञ्जलि पुरुर्वाः पुष्यः पृथुः पाण्डवाः विश्वे वैदिक धर्म रक्षक ऋषि व्रातः सदा पान्तु नः देवापीर्वदन्तु शन्ततु गदा दाल्भ्योऽभिमन्युर्वसु रेभ्यः सौभरिजय बलि बलिमिति बौद्धायनो नैमिषः अश्वत्थाम विलेशयो द्रुपदको नेमिः मृकण्डुरयमो विश्वे वैदिक धर्म रक्षक ऋषि व्रातः सदा पान्तु नः आत्रेयो जनमे जय श्रवणकः सश्वेतकेतुर्लवः काकुतश्च विकुक्षि सञ्जय महा वीरः सुधन्वोदयः श्वेताशो नचिकेतलक्ष्मणपुरो श्रीक्षेमधन्वादयो विश्वे वैदिक धर्म रक्षक ऋषि व्रातः सदा पान्तु नः लोकाक्षी च वसन्तनोदयनको सव्याघ्रपादो जयः शाल्वः शूरकुशध्वजाज विदुरास्ते वासुदेवादयः ऋक्षेनारितुपर्णकर्णकदिवो दासेकलव्यादयो विश्वे वैदिक धर्म रक्षक ऋषि व्रातः सदा पान्तु नः प्रह्लादो डहरः सुभिक्ष्यललितौ शूरः शिलादित्यको बप्यो विक्रमभोजभतहरय स्ते गोपीचन्द्रादयः मानांशोदय नागनीपमलयाः पृथिवी प्रतापौ शिवौ विश्वे वैदिक धर्म रक्षक ऋषि व्रातः सदा पान्तु नः
पेङ्गी भृङ्गी मरीचिकर्दम मुखाः कलमाशपादो यदुर दुष्यन्तः सुरथः समाधिनहुषो हर्षः प्रियादिव्रतः अन्ये चापि तुलाधर प्रभृतयो लर्कश्च पारस्करो विश्वे वैदिक धर्म रक्षक ऋषि व्रातः सदा पान्तु नः अग्नि द्रोहरिरग्निबाहु सवनौ नाभिर्वसुः केतुमान् ज्योतिष्मान् द्युतिमानिलावृत हिरण्मद्रम्यकाहव्यकः पत्रः किं पुरुषः कृशाश्च ऋषभौ भद्राश्वमुख्याखिला विश्वे वैदिक धर्म रक्षक ऋषि व्रातः सदा पान्तु नः पुण्यास्ते मनवश्चतुर्दश शुभास्ते वालखिल्यादय इक्ष्वाकुः कुरुरन्ति देव रघवो रामो दिलीपोऽंशुमान् पालापङ्किरथो भगीरथकुसौ नागाश्च सेनादयो विश्वे वैदिक धर्म रक्षक ऋषि व्रातः सदा पान्तु नः सिंहालिच्छविमल्लशाः सहिताश्चन्द्राश्च चोलादयो गुप्तावरधनवर्मदेव सहजाः शाक्याशका विक्रमाः चाणक्यश्चरकश्च सश्रुतभटौ नागो नृगो माधवो विश्वे वैदिक धर्म रक्षक ऋषि व्रातः सदा पान्तु नः अन्ये स्वस्वकृति प्रसिद्ध यशसो ब्रह्मर्षिराजर्षयः शत्रुघ्नो भरतोऽथ लक्ष्मण बली कृष्णोद्भवो सात्यकी प्रद्युम्नोऽप्यसमञ्जसो वृषहरिश्चन्द्रो नरेन्द्रादयो विश्वे वैदिक धर्म रक्षक ऋषि व्रातः सदा पान्तु नः विश्वामित्र वसिष्ठ वत्स भरत व्यासंगिरो गौतमाः माण्डव्यात्रिपुलस्त्य धौम्यपुलः अष्टावक्रगर्गादयः मार्कण्डेय विभाण्डको शुकशता नन्दाश्वलोद्यालका विश्वे वैदिक धर्म रक्षक ऋषि व्रातः सदा पान्तु नः यास्को गालवयाज्ञवल्क्य जनको जाबाल्यगस्त्यादयो भारद्वाज उतथ्यलोमश कृपाः सूतादयः शौनकः दुर्वासा भृगु भार्गवौ च कुशिकः शाण्डिल्यगर्ग्यायणी विश्वे वैदिक धर्म रक्षक ऋषि व्रातः सदा पान्तु नः नन्दी नारद तुम्बुरुश्च कपिलो सौभास्कलो देवलः सिद्धास्ते सनकादयोरः गणः कौडिन्यशीव्यादय शृङ्गी गौतम शुस्य शृङ्गमनवो मान्धातमेधा ध्रुवाः विश्वे वैदिक धर्म रक्षक ऋषि व्रातः सदा पान्तु नः शाको दीर्घतमा दधीचिरुपमन्यः पिप्पलादादयो बार्हस्पत्यकणादपाणिनि बृहस्पत्यासुरोन्द्रादयः शङ्खः पञ्चशिखः पराशरवृषा मेधातिथिर्मुदगलो विश्वे वैदिक धर्म रक्षक ऋषि व्रातः सदा पान्तु नः मौद्गल्योऽथ धनञ्जयोऽसितभर
द्वाजानलो धर्मराड माण्डव्यासाङ्गिरसौ ययाति भरताः कण्वोत्तहारितकः शक्तिः कश्यप काश्यपोच्चवनको वात्सायनश्चक्रतो विश्वे वैदिक धर्म रक्षक ऋषि व्रातः सदा पान्तु नः वैशम्पायन पिप्पलायन बुधास्तौ जहनुकात्यायनो गोरक्षो जमदग्निजैमिनिषुन शेपाश्च सामस्रवाः गार्यः शाकलशाकटायन शकाः शाकस्य कौत्सादयो विश्वे वैदिक धर्म रक्षक ऋषि व्रातः सदा पान्तु नः भीष्मो भागुरिपिङ्गलौ च सगरो द्रोणः सहस्त्रार्जुनो बुद्धो वामनकासकृत्स्नशबराः पाण्डवम्बरीषादयः आपस्तम्ब पतञ्जलि पुरुर्वाः पुष्यः पृथुः पाण्डवाः विश्वे वैदिक धर्म रक्षक ऋषि व्रातः सदा पान्तु नः देवापीर्वदन्तु सन्ततु गदा दाल्भ्योऽभिमन्युर्वसु रेभ्यः सौभरिजय बलि बलिमिति बौद्धायनो नैमिषः अश्वत्थामविलेशयो द्रुपदको नेमिः मृकण्डुरयमो विश्वे वैदिक धर्म रक्षक ऋषि व्रातः सदा पान्तु नः आत्रेयो जनमे जय श्रवणकः सश्वेतकेतुर्लवः काकुततश्च विकुक्षि सञ्जय महा वीरः सुधन्वोदयः श्वेताशो नचिकेतलक्ष्मणपुरो श्रीक्षेमधन्वादयो विश्वे वैदिक धर्म रक्षक ऋषि व्रातः सदा पान्तु नः लोकाक्षी च वसन्तनोदयनको सव्याघ्रपादो जयः शाल्वः शूरकुशध्वजाज विदुरास्ते वासुदेवादयः ऋक्षेनाऋतुपर्णकर्णकदिवो दासेकलव्यादयो विश्वे वैदिक धर्म रक्षक ऋषि व्रातः सदा पान्तु नः प्रह्लादो डहरः सुभिक्ष्यललितौ शोरः शिलादित्यको बप्यो विक्रमभोजभतहरय स्ते गोपीचन्द्रादयः मानांशोदय नागनीपमलयाः पृथिवी प्रतापौ शिवौ विश्वे वैदिक धर्म रक्षक ऋषि व्रातः सदा पान्तु नः पेङ्गी भृङ्गी मरीचिकर्दम मुखाः कलमाशपादो यदुर् दुष्यन्तः सुरथः समाधिनहुषौ हर्षः प्रियादिव्रतः अन्ये चापि तुलाधर प्रभृतयो लर्कश्च पारस्करो विश्वे वैदिक धर्म रक्षक ऋषि व्रातः सदा पान्तु नः अग्निद्रोहरिरग्निबाहुसवनौ नाभिर्वसुः केतुमान् ज्योतिष्मान् द्युतिमानिलावृतहिरण्मद्रम्यकाहव्यकः पत्रः किं पुरुषः कृशाश्च ऋषभौ भद्राश्वमोख्याखिला विश्वे वैदिक धर्म रक्षक ऋषि व्रातः सदा पान्तु नः पुण्यास्ते मनवश्चतुर्दश शुभास्
तेवालखिल्यादय इक्ष्वाकुः कुरुरन्ति देवरघवो रामो दिलीपोऽंशुमान् पालापङ्किरथो भगीरथकुसौ नागाश्च सेनादयो विश्वे वैदिकधर्मरक्षक ऋषि व्रातः सदा पान्तु नः सिंहालिच्छविमल्लशाहसहिताश्चन्द्राश्च चोलादयो गुप्तावरधनवर्मदेवसहजाः शाक्याशका विक्रमाः चाणक्यश्चरकश्च सश्रुतभटौ नागो नृगो माधवो विश्वे वैदिकधर्मरक्षक ऋषि व्रातः सदा पान्तु नः अन्येष्वस्वकृतिप्रसिद्धयशसो ब्रह्मर्षिराजर्षयः शत्रुघ्नो भरतोऽथ लक्ष्मणबली कृष्णोद्भवो सात्यकी प्रद्युम्नोऽप्यसमञ्जसो वृषहरिश्चन्द्रौ नरेन्द्रादयो विश्वे वैदिकधर्मरक्षक ऋषि व्रातः सदा पान्तु नः विश्वामित्रवसिष्ठवत्स भरत व्यासङ्गिरो गौतमाः माण्डव्यात्रिपुलस्त्यधौम्यपुलः अष्टावक्रगर्गादयः मार्कण्डेयविभाण्डको शुकशता नन्दाश्वलोद्यालका विश्वे वैदिकधर्मरक्षक ऋषि व्रातः सदा पान्तु नः यास्को गालवयाज्ञवल्क्यजनको जाबाल्यगस्त्यादयो भारद्वाज उतथ्यलोमशकृपाः सूतादयः शौनकः दुर्वासा भृगुभार्गवौ च कुशिकः शाण्डिल्यगर्ग्यायणी विश्वे वैदिकधर्मरक्षक ऋषि व्रातः सदा पान्तु नः नन्दी नारद तुम्बुरुश्च कपिलो सौबास्कलो देवलः सिद्धास्ते सनकादयोरः गणः कौडिन्यशीव्यादय शृङ्गी गौतम शुस्य शृङ्गमनवो मान्धातमेधा ध्रुवाः विश्वे वैदिकधर्मरक्षक ऋषि व्रातः सदा पान्तु नः शाको दीर्घतमा दधीचिरूपमन्यः पिप्पलादादयो बार्हस्पत्यकणादपाणिनि बृहस्पत्यासुरोन्द्रादयः शङ्खः पञ्चशिखः पराशरवृषा मेधातिथिर्मुदगलो विश्वे वैदिकधर्मरक्षक ऋषि व्रातः सदा पान्तु नः मौद्गल्योऽथ धनञ्जयोऽसितभर द्वाजानलो धर्मराड् माण्डव्यासाङ्गिरसौ ययाति भरताः कण्वोत्तहारीतकः शक्तिः कश्यपकाश्यपोच्चवनको वात्सायनश्चक्रतु विश्वे वैदिकधर्मरक्षक ऋषि व्रातः सदा पान्तु नः वैशम्पायन पिप्पलायन बुधास्तौ जहनुकात्यायनो गोरक्षो जमदग्निजैमिनिषुन शेपाश्च सामस्रवाः गार्यः शाकलशाकटायन शकाः शाकस्य कोत्सादयो विश्वे वैदिकधर्मरक्षक ऋषि व्रातः सदा पान्तु नः भीष्मो भागुरिपिङ्गलौ च सगरो द्रोणः सहस्त्रार्जुनो
बुद्धो वामनकासकृत्स्नशबराः पाण्डवम्बरीषादयः आपस्तम्बपतञ्जलि पुरुर्वाः पुष्यः पृथुः पाण्डवाः विश्वे वैदिक धर्म रक्षक ऋषि व्रातः सदा पान्तु नः देवापीर्वदन्तु सन्ततु गदा दाल्भ्योऽभिमन्युर्वसु रेभ्यः सौभरिजय बलि बलिमिति बौद्धायनो नैमिषः अश्वत्थामविलेशयो द्रुपदको नेमिः मृकण्डुरयमो विश्वे वैदिक धर्म रक्षक ऋषि व्रातः सदा पान्तु नः आत्रेयो जनमे जय श्रवणकः सश्वेतकेतुर्लवः काकुतश्च विकुक्षि सञ्जय महा वीरः सुधन्वोदयः श्वेताशो नचिकेतलक्ष्मणपुरो श्रीक्षेमधन्वादयो विश्वे वैदिक धर्म रक्षक ऋषि व्रातः सदा पान्तु नः लोकाक्षी च वसन्तनोदयनको सव्याग्रपादो जयः शाल्वः शूरकुशध्वजाज विदुरास्ते वासुदेवादयः ऋक्षेनारितुपर्णकर्णकदिवो दासेकलव्यादयो विश्वे वैदिक धर्म रक्षक ऋषि व्रातः सदा पान्तु नः प्रह्लादो डहरः सुभिक्षललितौ शूरः शिलादित्यको बप्यो विक्रमभोजभतहरय स्ते गोपीचन्द्रादयः मानांशोदय नागनीपमलया पृथ्वी प्रतापौ शिवौ विश्वे वैदिक धर्म रक्षक ऋषि व्रातः सदा पान्तु नः पेङ्गी भृङ्गी मरीचिकर्दममुखाः कलमाशपादो यदुर् दुष्यन्तः सुरथः समाधिनहुषौ हर्षः प्रियादिव्रतः अन्ये चापि तुलाधर प्रभृतयो लर्कश्च पारस्करो विश्वे वैदिक धर्म रक्षक ऋषि व्रातः सदा पान्तु नः अग्निद्रोहरिरग्निबाहु सवनौ नाभिर्वसुः केतुमान् ज्योतिष्मान् द्युतिमानिलावृत हिरण्मद्रम्यकाहव्यकः पत्रः किं पुरुषः कृशाश्च ऋषभौ भद्राश्वमोख्याखिला विश्वे वैदिक धर्म रक्षक ऋषि व्रातः सदा पान्तु नः पुण्यास्ते मनवश्चतुर्दश शुभास्ते वालखिल्यादय इक्ष्वाकुः कुरुरन्ति देव रघवो रामो दिलीपोऽंशुमान् पालापङ्किरथो भगीरथकुशौ नागाश्च सेनादयो विश्वे वैदिक धर्म रक्षक ऋषि व्रातः सदा पान्तु नः सिंहालिच्छविमल्लशाहसहिताश्चन्द्राश्च चोलादयो गुप्तावरधनवर्मदेव सहजाः शाक्याशका विक्रमाः चाणक्यश्चरकश्च सश्रुतभटौ नागो नृगो माधवो विश्वे वैदिक धर्म रक्षक ऋषि व्रातः सदा पान्तु नः अन्ये स्वस्वकृति प्रसिद्ध यशसो ब्रह्मर्षिराजर्षयः
शत्रुघ्नो भरतोऽथ लक्ष्मण बली कृष्णोद्भवो सात्यकी प्रद्युम्नोऽप्यसमञ्जसो वृषहरिश्चन्द्रौ नरेन्द्रादयो विश्वे वैदिकधर्मरक्षक ऋषि व्रातः सदा पान्तु नः विश्वामित्रवसिष्ठवत्स भरत व्यासङ्गिरो गौतमाः माण्डव्यात्रिपुलस्त्यधौम्यपुलः अष्टावक्रगरगादयः मार्कण्डेयविभाण्डको शुकशता नन्दाश्वलोद्यालका विश्वे वैदिकधर्मरक्षक ऋषि व्रातः सदा पान्तु नः यास्को गालव याज्ञवल्क्य जनको जाबाल्यगस्त्यादयो भारद्वाज उतथ्यलोमश कृपाः सूतादयः शौनकः दुर्वासा भृगु भार्गवौ च कुशिकः शाण्डिल्यगर्ग्यायणी विश्वे वैदिकधर्मरक्षक ऋषि व्रातः सदा पान्तु नः नन्दी नारद तुम्बुरुश्च कपिलो सौभास्कलो देवलः सिद्धास्ते सनकादयोरः गणः कौडिन्यशीव्यादय शृङ्गी गौतमशुस्य शृङ्गमनवो मान्धातमेधा ध्रुवाः विश्वे वैदिकधर्मरक्षक ऋषि व्रातः सदा पान्तु नः शाको दीर्घतमा दधीचिरुपमन्यः पिप्पलादादयो बार्हस्पत्यकणादपाणिनि बृहस्पत्यासुरोन्द्रादयः शङ्खः पञ्चशिखः पराशरवृषा मेधातिथिर्मुदगलो विश्वे वैदिकधर्मरक्षक ऋषि व्रातः सदा पान्तु नः मौद्गल्योऽथ धनञ्जयोऽसितभर द्वाजानलो धर्मराड् माण्डव्यासाङ्गिरसौ ययाति भरताः कण्वोत्तहारीतकः शक्तिः कश्यपकाश्यपोच्चवनको वात्सायनश्चक्रतु विश्वे वैदिकधर्मरक्षक ऋषि व्रातः सदा पान्तु नः वैशम्पायन पिप्पलायन बुधास्तौ जहनुकात्यायनो गोरक्षो जमदग्निजैमिनिषुन शेपाश्च सामस्रवाः गार्यः शाकलशाकटायन शकाः शाकस्य कौत्सादयो विश्वे वैदिकधर्मरक्षक ऋषि व्रातः सदा पान्तु नः भीष्मो भागुरिपिङ्गलौ च सगरो द्रोणः सहस्त्रार्जुनो बुद्धो वामनकासकृत्स्नशबराः पाण्डवम्बरीषादयः आपस्तम्ब पतञ्जलि पुरुर्वाः पुष्यः पृथुः पाण्डवाः विश्वे वैदिकधर्मरक्षक ऋषि व्रातः सदा पान्तु नः देवापीर्वदन्तु सन्ततु गदा दाल्भ्योऽभिमन्युर्वसु रेभ्यः सौभरिजय बलि बलिमिति बौद्धायनो नेमिषः अश्वत्थामविलेशयो द्रुपदको नेमिः मृकण्डुरयमो विश्वे वैदिकधर्मरक्षक ऋषि व्रातः सदा पान्तु नः आत्रेयो जनमे जय श्रवणकः सश्वेतकेतुर्लवः
काकुततश्च विकुक्षि संजय महा वीरः सुधन्वोदयः श्वेताशो नचिकेत लक्ष्मणपुरो श्रीक्षेमधन्वादयो विश्वे वैदिक धर्म रक्षक ऋषि व्रातः सदा पान्तु नः लोकाक्षी च वसन्तनोदयनको सव्याग्रपादो जयः शाल्वः शूरकुशध्वजाज विदुरास्ते वासुदेवादयः ऋक्षेनारितुपर्णकर्णकदिवो दासेकलव्यादयो विश्वे वैदिक धर्म रक्षक ऋषि व्रातः सदा पान्तु नः प्रह्लादो डहरः सुभिक्ष्य ललितौ शोरः शिलादित्यको बप्यो विक्रम भोज भतहरय स्ते गोपी चन्द्रादयः मानांशोदय नागनीपमलया पृथिवी प्रतापौ शिवौ विश्वे वैदिक धर्म रक्षक ऋषि व्रातः सदा पान्तु नः पेङ्गी भृङ्गी मरीचिकर्दम मुखाः कलमाशपादो यदुर दुष्यन्तः सुरथः समाधिनहुषौ हर्षः प्रियादिव्रतः अन्ये चापि तुलाधर प्रभृतयो लर्कश्च पारस्करो विश्वे वैदिक धर्म रक्षक ऋषि व्रातः सदा पान्तु नः अग्निद्रोहरिरग्निबाहु सवनौ नाभिर्वसुः केतुमान् ज्योतिष्मान् द्युतिमानिलावृत हिरण्मद्रम्यकाहव्यकः पत्रः किं पुरुषः कृशाश्च ऋषभौ भद्राश्वमुख्याखिला विश्वे वैदिक धर्म रक्षक ऋषि व्रातः सदा पान्तु नः पुण्यास्ते मनवश्चतुर्दश शुभास्ते वालखिल्यादय इक्ष्वाकुः कुरुरन्ति देव रघवो रामो दिलीपोऽंशुमान् पालापङ्किरथो भगीरथकुसौ नागाश्च सेनादयो विश्वे वैदिक धर्म रक्षक ऋषि व्रातः सदा पान्तु नः सिंहालिच्छविमल्लशाहसहिताश्चन्द्राश्च चोलादयो गुप्तावरधनवर्मदेव सहजाः शाक्याशका विक्रमाः चाणक्यश्चरकश्च सश्रुतभटौ नागो नृगो माधवो विश्वे वैदिक धर्म रक्षक ऋषि व्रातः सदा पान्तु नः अन्ये स्वस्वकृति प्रसिद्ध यशसो ब्रह्मर्षिराजर्षयः शत्रुघ्नो भरतोत लक्ष्मण बली कृष्णोद्भवो सात्यकी प्रद्युम्नोऽप्यसमञ्जसो वृषहरिश्चन्द्रौ नरेन्द्रादयो विश्वे वैदिक धर्म रक्षक ऋषि व्रातः सदा पान्तु नः विश्वामित्र वसिष्ठ वत्स भरत व्यासंगिरो गौतमाः माण्डव्यात्रिपुलस्त्यधौम्यपुलः अष्टावक्रगर्गादयः मार्कण्डेयविभाण्डको शुकशता नन्दाश्वलोद्यालका विश्वे वैदिक धर्म रक्षक ऋषि व्रातः सदा पान्तु नः यास्को गालवयाज्ञवल्क्य जनको जाबाल्यगस्त्यादयो भारद्वाज उतथ्यलोमश कृपाः
सूतादयः शौनकः दुर्वासा भृगुभार्गवौ च कुशिकः शाण्डिल्यगर्ग्यायणी विश्वे वैदिकधर्मरक्षक ऋषि व्रातः सदा पान्तु नः नन्दी नारद तुम्बुरुश्च कपिलो सौभास्कलो देवलः सिद्धास्ते सनकादयोरः गणः कौडिन्यशीव्यादय शृङ्गी गौतमशुस्य शृङ्गमनवो मान्धातमेधा ध्रुवाः विश्वे वैदिकधर्मरक्षक ऋषि व्रातः सदा पान्तु नः शाको दीर्घतमा दधीचिरुपमन्यः पिप्पलादादयो बार्हस्पत्यकणादपाणिनि बृहस्पत्यासुरोन्द्रादयः शङ्खः पञ्चशिखः पराशरवृषा मेधातिथिर्मुदगलो विश्वे वैदिकधर्मरक्षक ऋषि व्रातः सदा पान्तु नः मौद्गल्योऽथ धनञ्जयोऽसितभर द्वाजानलो धर्मराड् माण्डव्यासाङ्गिरसौ ययाति भरताः कण्वोत्तहारीतकः शक्तिः कश्यप काश्यपोच्चवनको वात्सायनश्चक्रतु विश्वे वैदिकधर्मरक्षक ऋषि व्रातः सदा पान्तु नः वैशम्पायन पिप्पलायन बुधास्तौ जहनुकात्यायनो गोरक्षो जमदग्निजैमिनिषुन शेपाश्च सामस्रवाः गार्यः शाकलशाकटायन शकाः शाकस्य कोत्सादयो विश्वे वैदिकधर्मरक्षक ऋषि व्रातः सदा पान्तु नः भीष्मो भागुरिपिङ्गलौ च सगरो द्रोणः सहस्त्रार्जुनो बुद्धो वामनकासकृत्स्नशबराः पाण्डवम्बरीषादयः आपस्तम्बपतञ्जलिपुरुर्वाः पुष्यः पृथुः पाण्डवाः विश्वे वैदिकधर्मरक्षक ऋषि व्रातः सदा पान्तु नः देवापीर्वदन्तु शन्ततु गदा दाल्भ्योऽभिमन्युर्वसु रेभ्यः सौभरिजय बलि बलिमिति बौद्धायनो नैमिषः अश्वत्थामविलेशयो द्रुपदको नेमिः मृकण्डुरयमो विश्वे वैदिकधर्मरक्षक ऋषि व्रातः सदा पान्तु नः आत्रेयो जनमे जयश्रवणकः सश्वेतकेतुर्लवः काकुततश्च विकुक्षि सञ्जय महा वीरः सुधन्वोदयः श्वेताशो नचिकेतलक्ष्मणपुरो श्रीक्षेमधन्वादयो विश्वे वैदिकधर्मरक्षक ऋषि व्रातः सदा पान्तु नः लोकाक्षी च वसन्तनोदयनको सव्याघ्रपादो जयः शाल्वः शूरकुशध्वजाज विदुरास्ते वासुदेवादयः ऋक्षेनारितुपर्णकर्णकदिवो दासेकलव्यादयो विश्वे वैदिकधर्मरक्षक ऋषि व्रातः सदा पान्तु नः प्रह्लादोडहरः सुभिक्ष्यललितौ शोरः शिलादित्यको बप्यो विक्रमभोजभतहरय
स्ते गोपी चन्द्रादयः मानांशोदय नागनीपमलयाः पृथिवी प्रतापौ शिवौ विश्वे वैदिक धर्म रक्षक ऋषि व्रातः सदा पान्तु नः पेङ्गी भृङ्गी मरीचिकर्दम मुखाः कलमाशपादो यदुर दुष्यन्तः सुरथः समाधि नहुषौ हर्षः प्रियादिव्रतः अन्ये चापि तुलाधर प्रभृतयो लर्कश्च पारस्करो विश्वे वैदिक धर्म रक्षक ऋषि व्रातः सदा पान्तु नः अग्नि द्रोहरिरग्निबाहु सवनौ नाभिर्वसुः केतुमान् ज्योतिष्मान् द्युतिमानिलावृत हिरण्मद्रम्यकाहव्यकः पत्रः किं पुरुषः कृशाश्च ऋषभौ भद्राश्वमोख्याखिला विश्वे वैदिक धर्म रक्षक ऋषि व्रातः सदा पान्तु नः पुण्यास्ते मनवश्चतुर्दश शुभास्ते वालखिल्यादय इक्ष्वाकुः कुरुरन्ति देव रघवो रामो दिलीपोऽंशुमान् पालापङ्किरथो भगीरथकुसौ नागाश्च सेनादयो विश्वे वैदिक धर्म रक्षक ऋषि व्रातः सदा पान्तु नः सिंहालिच्छविमल्लशाखसहिताश्चन्द्राश्च चोलादयो गुप्तावरधनवर्मदेव सहजाः शाक्याशका विक्रमाः चाणक्यश्चरकश्च सश्रुतभटौ नागो नृगो माधवो विश्वे वैदिक धर्म रक्षक ऋषि व्रातः सदा पान्तु नः अन्ये स्वस्वकृति प्रसिद्ध यशसो ब्रह्मर्षिराजर्षयः शत्रुघ्नो भरतोऽथ लक्ष्मण बली कृष्णोद्भवो सात्यकी प्रद्युम्नोऽप्यसमञ्जसो वृषहरिश्चन्द्रौ नरेन्द्रादयो विश्वे वैदिक धर्म रक्षक ऋषि व्रातः सदा पान्तु नः।